നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिकाराष्ट्र डॉलर् विरुद्ध्य इरान् राष्ट्रस्य रियाल् मुद्रामूल्यस्य अपजये सति मूल्यवृद्धिवर्धनहेतोः इरान् राष्ट्रे जनानां प्रक्षोभः आरभत। चतुर्थदिनेऽपि सञ्जातप्रक्षोभणं निरोद्धुं रक्षिपुरुषसाहाय्येन सर्वकारः यज्ञं करोति च। तत्त्वतः प्रक्षोभः खमनैविरुद्धरूपेण एव अजायत। राष्ट्रराजधान्यां टेह्रान् नगरे सञ्जातप्रक्षोभः राष्ट्रस्य इतरदेशेषु विस्तीर्णमस्ति। रक्षिपुरुषाः अश्रुवातकम् उपयुज्य प्रक्षोभकान् निरोद्धुम् आरभन्ते। पश्चिम इरान् लोर्द्गन् इर्षगान् पत्तनेषु सञ्जाते संघर्षे बहुजनाः रक्षिपुरुषाश्च निहताः सन्ति। पाश्चात्य उपरोधात् परं वित्तप्रतिसन्धिं प्राप्ते राज्ये मुद्रायाः अपजयः ऊनत्वे सति एव समस्याः समभवन्। पञ्चविंशत्युत्तर-द्विसहस्रतमे वर्षे भारतराष्ट्रे 12.8 लक्षं वैद्युतद्विचक्रयानानि विक्रीतानि इति वार्ता। अतीतवर्षमपेक्ष्य अस्मिन् वर्षे 11% वर्धना अत्र रेखाङ्किता अस्ति। द्विचक्रयानविपण्याम् ओलासङ्घस्य यानम् अधिक्रम्य TVS द्विचक्रयानसङ्घस्य विपण्यां मेधावित्वम् अपि अतीतवर्षे समभवत्। 3 लक्षं यानानि विक्रीय एव TVS सङ्घः विपण्यां प्रथमस्थानम् अलञ्चकार। अतीतवर्षमपेक्ष्य 8% विपणिवर्धना एव TVS सङ्घेन रेखाङ्किता अस्ति। वैद्युत द्विचक्रयानविपण्यां 23% विहितमेव अद्य TVS सङ्घस्य अस्ति। बजाज् ओटो वैद्युत सङ्घः 21% विहितं सम्पाद्य द्वितीयस्थानं च अलभत। धन्यवादः।